श्री गुरुभ्यो नमः। अच्छस्फटिकसच्छाय तनुरादृतकच्छपि वाचामधीश्वरी देवी वाचमच्छां प्रयच्छतु। अयि सहृदय रसिकाः सर्वेभ्यः प्रणामः। इदानीमहं लक्षणाविषये यथाशास्त्रं प्रयते। लक्षणा नाम शक्तिः। तत्र शक्तिस्त्रिधा अभिधा लक्षणा व्यञ्जना चेति। अभिधा नाम पदपदार्थ बोधिका शक्ति अभिधा। ततश्च लक्षणा शब्दार्थयोः मध्ये सामञ्जस्य व्यवस्थापिका शक्ति लक्षणा। पुनः कल्पिका शक्ति कल्पिता या च शक्ति सा शक्ति व्यञ्जना। पुनः शक्तिरिति कथनेन शब्दस्य आपत्नम् अवश्यमेव भवति इति शब्दोऽपि तत्र स्वीकर्तव्यः। शब्दः त्रिधा वाचकः लक्षकः व्यञ्जकश्चेति। पुनः मम्मटाचार्यः वक्ति यत् समुख्योऽर्थस्तत्र मुख्यो व्यापारोऽस्याभिधोच्यते। तत्र प्रथमा या च शक्ति वर्तते सा अभिधा शक्ति वर्तते। तस्य लक्षणं मम्मटाचार्येण स्वकाव्यप्रकाशस्य द्वितीयोल्लासे दत्तं वर्तते। मुखमिव मुख्यः। यथा शरीरेषु सर्वेषु अङ्गेषु मुखस्य प्रधानत्वेन वरीवर्ति, तथैव तत्र त्रिषु शक्तिषु मध्ये लक्षणा शक्ति प्रथमा मुख्य अभिधा शक्ति प्रथमा मुख्या शक्ति वर्तते। तत्र अस्य व्यापारः कः इति उच्यमाणे सत्यां तत्र अभिधा व्यापारः भवति। पुनः अभिधायाः भेदे यदि गच्छामश्चेत् योगरूढादयः चत्वारः भेदाः स्वीकृताः सन्ति। तत्र समयाभावात् प्रकृतमनुसरामः। लक्षणा इति सामञ्जस्य बोधिका या च शक्ति वर्तते। तस्याः लक्षणं तत्र मम्मटेन द्वितीयोल्लासे काव्यप्रकाशस्य दत्तं वर्तते। मुख्यार्थबाधे तद्योगे रूढितोऽथ प्रयोजनात् अन्योर्थो लक्ष्यते यत्सा लक्षणारोपिता क्रिया। आरोपिता क्रिया लक्षणा इति तत्र लक्षणमस्ति। पुनः हेतुत्रयं यत्र प्राप्यते तत्रैव लक्षणा भवति इति मतं मम्मटस्य। पुनः मुख्यार्थबाधः इति किं? मुख्यार्थबाधः नाम क्वचिद् अन्वयानुपत्ति क्वचित् तात्पर्यानुपत्ति इति प्रायः सर्वेषाम् आचार्याणां मते ऐकमत्यं प्रतिभाति। केचन तथा न स्वीकुर्वन्ति, केचन तथा वदन्ति यत् तात्पर्यानुपत्तिरेव तत्र मुख्यार्थबाधस्य अथवा लक्षणायाः बीजमिति। तत्र तात्पर्यानुपत्तिरेव लक्षणायाः बीजमिति प्रायः स्वीकुर्वन्ति आचार्याः। तत्र यदि याथार्थ्येन स्वीकुर्मश्चेत् तात्पर्यानुपत्तिरेव लक्षणायाः बीजमिति निश्चितं भवति। परन्तु कुत्रचित् अन्वयानुपत्तेः अपि आवश्यकता भवति इति कृत्वा आचार्य मम्मटः तथा च ये च टीकाकाराः मम्मटकाव्यस्य सन्ति, एतेपि क्वचित् तात्पर्यानुपत्ति क्वचित् अन्वयानुपत्तिरेव उभयोः तत्र साधारण्येन तत्र व्यवहारः वदन्ति। पुनः अन्वयानुपत्तिविषये यद् साहित्यदर्पणकारः विश्वनाथः अपि वक्ति वाक्ये सामञ्जस्यम् आकाङ्क्षा योग्यता आसक्ति इत्यादिना भवति इति। पुनः ये मीमांसकाः तेपि तथैव वदन्ति इति कृत्वा योग्यतादीनाम् अभावः लक्षणायामपि स्वीकर्तव्यः भवति। पुनः तत्र लक्षणाविषये सम्बन्धापेक्षापि भवति। स च सम्बन्धः
पञ्चप्रकारकः वर्तते। तत्र अभिधेयेन सामीप्यात् सारूप्यात् समवायतः वैपरीत्यात् क्रियायोगात् लक्षणा पञ्चधामता इति केचन उक्तवन्तः। पुनः तत्र मञ्जूषायां तास्त्यात् ताद्धर्म्यात् तथैव इत्यादयः तत्र व्यवस्था व्यवस्थापिता वर्तते। यदि सामीप्य संबंध विषये विचारयामश्चेत् आयाति गंगायां घोषः। सारूप्य विषय यदि विचारयामश्चेत् सिंहो माळवकः इति। अभिधेयेन सामीप्यात् सारूप्यात् समवायतः समवाय विषय यदि विचारयामः तदा आयाति हस्तवन् मनुष्यः उतवा तत्र मुखवन् मनुष्यः इति। एकमेव अङ्गं स्वीकृत्य वदामः यत् अङ्गवान् अङ्ग एव पुरुषः अङ्गवान् पुरुषः तु भवति, परन्तु सः केवलं तेन एकेन एव अङ्गेन मनुष्यः न भवितुमर्हति। बहूनाम् अङ्गानां तत्र समवायः भवति इति कृत्वा, परन्तु यानि च अङ्गानि सन्ति तानि समवायसम्बन्धेन शरीरसम्पृक्तानि भवन्ति इति कृत्वा तत्र लक्षणया व्यवहारः भवति। पुनः समवायः नाम तत्र नित्यसम्बन्धः समवायः, यथा तर्कसङ्ग्रहादौ लक्षणं दत्तं वर्तते। समवायो नाम हस्तशरीरयोः यः सम्बन्धः तत्र समवायः। नित्यसम्बन्धः यत्र नित्यसम्बन्धः नाम येन विना यथा धूमवान् यत्र यत्र धूमः तत्र तत्र बह्निः इति समवायसम्बन्धः अत्र स्वीकर्तुं शक्यते। यथा धूमः यत्र दृश्यते तत्र अवश्यमेव स्वीकर्तव्यं यत् अत्र अग्निः अस्ति एव इति कृत्वा धूमस्य अग्न्यभावे सत्त्वमेव न भवति इति कृत्वा तत्र यत्र यत्र धूमः तत्र तत्र अग्निः इति समवायसम्बन्धः स्वीकर्तुं शक्यते। पुनः वैपरीत्यं नाम कुत्रचित् यत् तत्र सकारात्मक वाक्यात् तत्र नकारात्मकः अर्थः स्वीकर्तव्यः इति तत्र उक्तं वर्तते। यथा काव्यप्रकाशस्य चतुर्थे उल्लासे दत्तं वर्तते। उपकृतं बहु तत्र किमुच्यते इत्यपि तत्र तस्य उदाहरणरूपेण स्वीकर्तुं शक्यते। क्रियायोगः, तत्र क्रियायोगः नाम क्रियया सह एका क्रिया भवति। एका क्रिया यदस्ति तस्याः क्रियायाः तत्र एकः तत्र एकेन सह सम्बन्धः भवति। तेनैव तस्याः क्रियायाः ये च कर्तारः सन्ति तैः सह यः सम्बन्धः सः सम्बन्धः अत्र लक्षणविषये स्वीकर्तव्यः भवति। वस्तुतः लक्षण इति सम्बन्धः अत्र आचार्यैः प्रायः सर्वेपि आचार्याः तथैव स्वीकृताः। यथा सामीप्यसम्बन्धः सारूप्यसम्बन्ध एव लक्षण इति तत्र ते आचार्याः स्वस्वग्रन्थे स्वीकृताः सन्ति। पुनः इदानीं गङ्गायां घोषः इत्यस्मिन् वाक्ये गच्छामः। गंगा इति किं? गंगा नाम भगीरथरथ खातावच्छिन्न चलत जल प्रवाह रूपो गंगा। अर्थात भगीरथस्य यः रथः वर्तते तस्य रथस्य यत्र यत्र गतिः वर्तते, यत्र यत्र गमनम् अभूत् तस्मिन्नेव यत्र रथस्य अनुसरणं कृतवती या गंगा यत्र यत्र गता तत् यस्मिन् स्थाने तत्र भगीरथ रथस्य रेखा वर्तते, तस्यां रेखायामेव तस्याः रेखायाः अनुसरणं कृत्वा गंगा गतवती, सा एव गंगा
यदि कुत्रचित् गङ्गायाः जलं स्वीकृत्य नीयते चेत् तत्र गङ्गा नास्ति इति व्यवहारः क्रियते। गङ्गा इति कथनेन जलप्रवाहः अस्ति चेत् तदा जलप्रवाहः नाम तत्र खातावच्छिन्न जलप्रवाहः इति स्वीकर्तव्यः भवति। पुनः घोष नाम आभीरपल्ली घोषः। आभीरपल्ली इति अहिराणां बस्ति इति केषाञ्चन आचार्याणां मतं वर्तते। पुनः तत्र इदं तत्र अभिधया अयमर्थः तत्र ज्ञातुं शक्यते। पुनः एतत्तु शब्दस्य अर्थः वर्तते। पुनः शब्दार्थयोः यदि वाक्यबोधं कुर्मश्चेत् शब्दार्थयोः सामञ्जस्यम् अवश्यमेव स्वीकर्तव्यं भवति। तद्धिया अत्र गङ्गा शब्दे सप्तमी विभक्ति वर्तते, घोषपदे तत्र प्रथमा विभक्ति वर्तते। तस्मात् गङ्गापदे आधारस्य बोधिका विभक्ति, घोषपदे आदेयस्य बोधिका विभक्ति वर्तते। तस्मात् आधाराधेय भावः अत्र व्यवस्थापनीयः भवति। परन्तु गङ्गा यत् पदं वर्तते, गङ्गायाः पदमेव प्रवाहरूपः अर्थः इति कृत्वा तत्र घोषस्य तत्र कुत्रचित् यद् स्थलरूपं स्थानं वर्तते, जलभिन्नं यद् स्थानं वर्तते तत्रैव स्थितिः भवितुमर्हति इति कृत्वा अत्र आधेयतायाः तत्र व्यवस्था एव न भवति इति कृत्वा अत्र मुख्यार्थबाधः भवति। पुनः अत्र योग्यता गंगा पदे योग्यता अपि नास्ति, यथा वाक्ये अपेक्षितः भवति आकांक्षा योग्यता सन्निधि इत्यादयः, तथा अत्र योग्यतायाः गङ्गापदे अभावः इति गङ्गा यद् गङ्गापदं वर्तते तत्र गङ्गापदे धारण तत्र घोषधारण सामर्थ्य भावः वर्तते। पुनः किं कुर्मः, अभि मुख्यार्थबाधं प्रति गच्छामः। मुख्यार्थबाधं नाम किं, यः मुख्यार्थः, मुख्यार्थस्य मुख्यार्थानां परस्परं यः सम्बन्धाभावः तत्र मुख्यार्थस्य अभावः इति। तत्र मुख्यार्थस्य अभावे यदि गच्छामः तदा अन्वयानुपत्ति तात्पर्यानुपत्त्योः तत्र व्यवस्था स्वीकर्तव्या भवति। तस्मिन् विषये पूर्वमपि उक्तम्, इदानीमपि वच्मि यत् मुख्या अन्वयानुपत्ति कुत्रचित् स्वीक्रियते, प्रायः सर्वेषु स्थलेषु तात्पर्यानुपत्तिः स्वीकर्तव्या एव भवति। कुत्रचित् तात्पर्यानुपत्तेः प्रभावः न भवति, अर्थात् कुत्रचित् अन्वयानुपत्तिं विना कार्यं भवितुं नार्हति इति कृत्वा अन्वयानुपत्तिः अपि स्वीकर्तव्या इति तत्र आचार्याणां मतं। पुनः तात्पर्यानुपत्तिः तु अवश्यमेव अनुसर्तव्या इति लक्षणाविषये तत्र न केषाञ्चन आचार्याणां विमतिरिति तत्र व्यवस्था भवति। पुनः मुख्यार्थबाधः अर्थात् परस्परसम्बन्धाभावः। पुनः तद्योगः, तद् इति कृत्वा तद् माने तत्पदं गङ्गापदं गङ्गापदेन सह योगः, तत्र गङ्गायाः या व्यवस्था वर्तते तत् तटावच्छिन्ना गङ्गा भवति इति कृत्वा गङ्गापदेन सह तटस्य योगः वर्तते इति कृत्वा तद्योगोऽपि तत्र अत्र अस्ति इति सञ्जातं। पुनः रूढि अथवा प्रयोजनवती इति स्वीकर्तव्या भवति लक्षणं। तदा रूढि नाम प्रसिद्धिः नाम किं, कस्यचिदपि शब्दस्य कोऽपि अर्थः भवति इति कृत्वा तत्र अर्थस्य द्विधा व्यवस्था भवति। एका तु योगार्थः, द्वितीय रूढ्यर्थः। योगार्थः नाम तत्र न गच्छामः, इदानीं केवलं प्रकृतम् अनुसरामः। प्रथमः रूढार्थः इति कृत्वा यथा जगति
कमपि शब्दं स्वीकुर्मः चेत् तस्य योगर्थः अर्थात् व्याकरणजन्य पदार्थजन्य यः अर्थः तमर्थं परित्यज्य किमपि अन्यम् अर्थं यदि स्वीक्रियते चेत् ऋणार्थः प्रसिद्धि अर्थः इति व्यवस्था अस्ति। पुनः ऋणी अथवा प्रयोजनवती इति दत्तं वर्तते। प्रयोजनवान् इति यदि कमपि शब्दं वदामश्चेत् तस्य कमपि प्रयोजनम् अनुद्दिश्य यथा उक्ति वर्तते कमपि प्रयोजनम् आश्रित्य एव शब्दम् उच्चार्यामः इति तत्र व्यवस्था वर्तते। तेनैव अत्र किं जातं गङ्गापदं गङ्गापद प्रयोजकः यः वक्ता वर्तते सः कमपि विशिष्टं प्रयोजनम् आश्रित्य गङ्गापदं प्रयुक्तम् इति कृत्वा तत्र व्यवस्था सञ्जाता। अत्र मुख्यार्थवादः तद्योगः पुनः प्रयोजनवान् इति शब्दः इदानीं प्राप्तः। तत्कृत्वा पुनः लक्षणारोपिता क्रिया वर्तते। पुनः गङ्गापदेन गङ्गाभिन्न तट अर्थः आयाति इति कृत्वा गङ्गातटे घोष इति सामञ्जस्यं भवति इति कृत्वा लक्षणायाः अत्र समन्वयः सञ्जातः। अत्र अन्वयानुपत्तिः अन्वयन्नाम अन्वयानुपत्तिरेव अन्वय तत्र सामीप्यसम्बन्धेन अन्वयानुपत्तिः तु अस्ति एव, सामीप्यसम्बन्धेन अत्र लक्षणम् अस्ति। सामीप्यसम्बन्धं नाम यद् गङ्गापदं वर्तते तस्य शक्यार्थः प्रवाहः, प्रवाहेन सह सम्बन्धः तटस्य सम्बन्धः तत्र तटस्य सामीप्यरूपसम्बन्धः सा एव सामीप्यसम्बन्धः एव लक्षणः इति जातः लक्षणा जाता। तस्मात् गङ्गायाः तटे घोष इति निष्पन्नम्। एतदेव उक्त्वा विरमामि। सर्वेभ्यः धन्यवादाः, नमस्कारः, प्रणामः।